ஸ்ரீமன் நாராயணியம் தசகம் 92 கர்ம மிஸ்ர பக்திஹி கர்மத்தோடு கூடிய பக்தி. ஸ்ரீ ஹரையே நமக. கோபிகா ஜீவனஸ்மரணம். கோவிந்த கோவிந்தா. வேதை சர்வாணி கர்மாண்ய பலபரதயா வர்ணிதானீதி புத்வா தானி त्वय्यर्पितान्येव हि समनुचरन् यानि नैष्कर्म्यमीश मा भूद्वेदैर्निषिद्धे कुहचिदपि मनः कर्म वाचां प्रवृत्तिः दुर्वर्जं चेदवाप्तं तदपि खलु भवत्यर्पये चित्प्रकाशे यस्त्वन्यः कर्मयोगस्तव भजनमयस्तत्र चाभीष्टमूर्तिं हृद्यां सत्त्वैकरूपां दृशति हृदि मृदि क्वापि वा भावयित्वा पुष्पैर्गन्धै निवेद्यैरपि च विरचितैः शक्तितो भक्तिपूतैः नित्यं वर्यां सपर्यां विदधदै विभो त्वत्प्रसादं भजेयं। स्त्रीशूद्रास्त्वत्कथादिश्रवणविरहिता आसतां ते दयार्हाः त्वत्पादासन्नयातान् द्विजकुलजनुषो हन्त शोचाम्यशान्तान् वृत्त्यर्थन्ते यजन्तो बहुकथितमपि त्वामनार्कर्णयन्तो दृप्ता विद्याभिजात्यै किमु न विदधते तादृशं मा कृथा माम्। पापोऽयं कृष्ण रामेत्यभिलपति निजं गूहितुं दुश्चरित्रं निर्लज्जस्यास्य वाचा बहुतर कथनीयानि मे विघ्नितानि। भ्राता मे वन्द्यशीलो भजति किल सदा विष्णुमित्थं बुधांस्ते निन्दन्त्युच्चैर्हसन्ति त्वयि निहितमतिं तादृशं मा कृथा माम्। श्वेतच्छायं कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां सृक्सृवाद्यङ्कितमरुणतनुं यज्ञरूपं यजन्ते सेवन्ते तन्त्रमार्गैर्विलसदरिगदं द्वापरे श्यामलाङ्गं नीलं सङ्कीर्तनाद्यैरिह कलिसमये मानुषास्त्वां भजन्ते। सोऽयं कालय्य कालो जयति मुररिपो यत्र सङ्कीर्तनाद्यैर्निर्यत्नैरेव मार्गैरखिलदनचिरात् त्वत्प्रसादं भजन्ते। जातास्त्रेता कृतादौ अपि हि किल कलौ सम्भवं कामयन्ते दैवा तत्रैव जातान् विषय विषरसैर्मा विभो वञ्चयास्मान्। भक्तास्तावत् कलौ स्युर्द्रमिल भुवि ततो भूरिशस्तत्र चोच्चैः कावेरीं ताम्रपर्णेमनु किल कृतमालां च पुण्यां प्रतीचीं हा मामप्येतदन्तर्भवमपि च विभो किञ्चिदञ्चद्रसं त्वयि आशापाशैर्निबध्य भ्रमयण भगवन् पूरय त्वन्निषेवां। दृष्ट्वा धर्मद्रुहं तं कलिमपकरुणं प्राङ्मखीक्षित् परीक्षेत् हन्तुं व्याकृष्टखड्गोऽपि न विनिहितवान् सारवेदी गुणांशात् त्वत्सेवाद्याशु सिद्ध्येद सदिह न तथा त्वत्परे चैष भीरुः यत्तु प्रागेव रोगादिभिरपहरते तत्र हा शिक्षयैनं। गङ्गा गीता च गायत्र्यपि च तुलसिका गोपिका चन्दनं तत् सालग्रामादिपूजा परपुरुष तथैकादशी नाम वर्णाः। एतान्यष्टाप्ययत्नान्ययि कलिसमये त्वत्प्रसादप्रवृद्ध्या क्षिप्रं मुक्तिप्रदानेत्यभिदधुर्षयस्तेषु मां सज्जयेथाः। देवर्षीणां पितॄणामपि न पुनर्णे किङ्करो वास भूमन् योऽसौ सर्वात्मना त्वां शरणमुपगतः सर्वकृत्यानि हित्वा तस्योत्पन्नं विकर्माप्यखिलमपनुदस्येव चित्तस्थितस्त्वं तन्मे पापोत्ततापान् पवनपुरपतेरुन्धि भक्तिं प्रणीयाः। श्रीहरये नमः। गोपिका जीवनस्मरणं। गोविन्द गोविन्द।